वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरणसिद्धान्तलघुमञ्जूषायां निपातार्थप्रकरणे इवार्थविचारे चतुर्थम् अंशं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति उपमानानि सामान्यवचनैः, घनश्यामः, शस्त्रीश्यामा इत्यादीनि उदाहरणानि। तत्र बोधः उपमानश्यामघनाभिन्नः श्यामो देवदत्तः इति पूर्वं सिद्धान्तितं वर्तते। तदुत्तरं सूत्रम् उपमितं व्याघ्रादिभिः सामान्याप्रयोगे पुरुषव्याघ्रः पुरुषः व्याघ्र इव तस्य विवरणम्। प्रधानं सापेक्षमपि समर्थं भवति इति ज्ञापनार्थं सामान्याप्रयोगे इति विवरणम्। उपमितम् इति सूत्रस्थ भाष्यमवलम्ब्य पुरुषो व्याघ्र इव शूरः इत्यादौ कश्चन विचारः। ततः प्रधानस्य सापेक्षस्यापि समासः अत्र समर्थसूत्रस्थं भाष्यं प्रमाणत्वेन प्रदर्शनम्। तदुत्तरं सादृश्यम् अतिरिक्तः पदार्थो वा न वा इति विचारः। अन्तिमः अंशः अभेदेपि सादृश्यम् इत्यत्र भाष्यं प्रमाणत्वेन प्रदर्शनम्। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः उपमानानि सामान्यवचनैः इति सूत्रं पूर्वं व्याख्यातं। तदुत्तरसूत्रं वर्तते उपमितं व्याघ्रादिभिः सामान्याप्रयोगे। अस्य उदाहरणं किं? पुरुषः व्याघ्र इव पुरुषव्याघ्रः, पुरुषः व्याघ्र इव शूरः। अत्र सापेक्षमसमर्थवत् असामर्थ्यात् समासस्य प्राप्तिरेव नास्ति। सामान्याप्रयोगे इति किमर्थम् इति विचारः। तद्व्यर्थं सत् सापेक्षमपि समर्थं भवति इति ज्ञापयति इति प्रतिपाद्यते। तत्र उपमितसमासवारणाय सामान्याप्रयोगे इति पदं स्वांशे चरितार्थम्। प्रधानस्य सापेक्षस्यापि समासः इत्यत्र समर्थसूत्रस्थं भाष्यं प्रमाणत्वेन प्रदर्श्यते। उपमेयस्य नित्यसापेक्षत्वं भवतु नाम, परन्तु नित्यसापेक्षत्वं न समासप्रयोजकं किन्तु तस्य गमकत्वम् इति प्रतिपादनम्। सादृश्यम् अतिरिक्तः पदार्थः न भवति इति पक्षद्वयम्। नैयायिकाः सादृश्यं न अतिरिक्तः पदार्थः इति अभिप्रयन्ति। अतिरिक्त एव इति मञ्जूषाकाराणाम् आशयः। सादृश्यस्य यदि अतिरिक्तपदार्थत्वं तर्हि संख्याविरोधः किल इति शङ्कापरिहारः। अभेदेपि सादृश्यं तत्र अकर्तरिचकारके संज्ञायाम् इति सूत्रस्थं भाष्यं प्रमाणम्। एकस्य आवृत्य यदि अनेकत्वम् अङ्गीक्रियेत तर्हि अनन्वयस्य उच्छेदः किल इति विचारः। उपमानानि सामान्यवचनैः, उपमानानि सामान्यवचनैः साधारणधर्मवद्बोधक उपमेयवाचकशब्दैः समस्यते इति पूर्वमुक्तं। तस्य उदाहरणं किं? घनश्यामः घन इव श्यामः, शस्त्रीव श्यामा शस्त्रीश्यामा इत्यादीनि उदाहरणानि। उभयत्र साधारणधर्मसम्बन्धः शब्दः। तत्र बोधः कथं जायते?
उपमानश्याम घनाभिन्नः श्यामः देवदत्तः इति बोधः। तदुत्तरसूत्रं किम्? उपमितं व्याघ्रादिभिः सामान्याप्रयोगे इति। उपमेयं व्याघ्रादिभिः उपमानैः समस्यते। कदा? सामान्याप्रयोगे, साधारणधर्मस्य अप्रयोगे। पुरुषः व्याघ्र इव, पुरुषव्याघ्रः। अत्र भाष्ये सामान्याप्रयोगे इति किमर्थम् इति शङ्का कृता। सामान्याप्रयोगे इति किमर्थम्? इह माभूत् पुरुषोऽयं व्याघ्र इव शूरः। पुरुषोऽयं व्याघ्र इव शूरः साधारणधर्मप्रयोगस्थले उपमितं व्याघ्रादिभिः इति समासः मा भूत्। तदर्थं सामान्याप्रयोगे इति समाहितम्। तत्र प्रश्नकर्तुः आशयः कः? सामान्यप्रयोगे तत् सापेक्षत्वे सापेक्षमसमर्थं भवति, सापेक्षम् असमर्थवद् भवति। पुरुषोऽयं व्याघ्रः शूरः, शूरपदसापेक्षत्वं वर्तते, अतः सापेक्षम् असमर्थवद् भवति। असामर्थ्यात् समासस्य प्रवृत्तिरेव नास्ति किल इति प्रष्टुः आशयः। तस्य समाधानमुच्यते। सामान्याप्रयोगे इति शक्यम् अवक्तुं। सामान्याप्रयोगे इति मास्तु तर्हि इह कस्मान्न भवति? पुरुषोऽयं व्याघ्र इव शूरः, पुरुषोऽयं व्याघ्र इव शूरः अत्र कुतो न भवति इत्युक्तौ तस्य समाधानं किमुक्तम्? असामर्थ्यात्। तदुत्तरं प्रश्नः कृतः, कथमसामर्थ्यं? समाधानमुक्तं सापेक्षमसमर्थं भवति इति। तदनन्तरं भाष्ये किमुक्तम्? एवं तर्हि सिद्धे सति सामान्याप्रयोगे इति प्रतिषेधं शास्ति तज्ज्ञापयत्याचार्यः। किं ज्ञापयति इत्युक्तं? भवति वै प्रधानस्य सापेक्षस्यापि समासः, प्रधानस्य सापेक्षस्यापि समासः। तदुत्तरं भाष्ये उक्तं किमेतस्य ज्ञापने प्रयोजनं? राजपुरुषोऽभिरूपः राजपुरुषो दर्शनीयः इति भाष्यम्। एतादृशं भाष्यम् अवलम्ब्य मञ्जूषायां विचारः प्रवृत्तः। स च ग्रन्थः इदानीं विव्रियते। पुरुषो व्याघ्र इव शूरः। तत्र बोधः कथं वक्तव्यः? उपमानशूरव्याघ्राभिन्नः शूरः पुरुषः इति बोधः। तत्र पुरुषः व्याघ्र इव समासः कुतो न भवति इति प्रश्नः। उपमानं किं? व्याघ्रः। व्याघ्रस्य उपमानस्य सविशेषणत्वेन शूरः, सविशेषणत्वेन सविशेषणम् असमर्थवत् इति न्यायेन असामर्थ्यात् समासस्य प्राप्तिरेव नास्ति। समर्थः पदविधिः। पुरुषः व्याघ्र इव तत्र समासः इष्टः। यत्र शूरशब्दस्यापि प्रयोगः वर्तते तत्र समासवारणाय सामान्याप्रयोगे इत्युक्तम्। परन्तु सविशेषणम् असमर्थवत्, सविशेषणत्वेन असामर्थ्यात् कुत्र? पुरुषो व्याघ्र इव शूरः समासस्य प्राप्तिरेव नास्ति। तर्हि समासवारणाय सामान्याप्रयोगे इति यत् पदं वर्तते तत्पदं व्यर्थमेव किल इति आक्षेपः। समाधीयते सापेक्षमसमर्थवत् इति न्यायः वर्तते, सत्यं।
परन्तु अयं न्यायः नित्यसापेक्षातिरिक्तविषयः। नित्यसापेक्षं यत्र यत्र नित्यम् अपेक्षते तत्र अस्य न्यायस्य प्रवृत्तिः नास्ति। उदाहरणम् उपमितं व्याघ्रादिभिः इति सूत्रं किल। उपमितम् उपमितं नाम उपमेयम्। उपमेयम् इत्युक्तौ मुखं। यदि उपमानं वर्तते तर्हि मुखस्य उपमेयत्वम्। उपमानेन नित्यसाकाङ्क्षम्। एवञ्च नित्यसाकाङ्क्षत्वेन कस्य उपमेयस्य साकाङ्क्षं नित्यसाकाङ्क्षं समर्थमेव भवति। उपमेयं व्याघ्रादिभिः उपमानवाचकशब्दैः समस्यते इति किल। साधारणधर्मसम्बन्धं विना व्याघ्रादीनाम् उपमानत्वं न संभवति। साधारणधर्मांशे उपमानस्य नित्यसापेक्षत्वम्। अतः नित्यसापेक्षत्वेन सापेक्षमसमर्थवद् भवति इति न्यायः प्रकृतेन प्रवर्तते। अतः सामान्यप्रयोगे उपमितं व्याघ्रादिभिः सामान्यप्रयोगे इति किमर्थम् इति प्रश्नः कृतः। साधारणधर्मवत्वेन नित्यसापेक्षत्वम् उपमानत्वम्। अतः तद्विषये सापेक्षमसमर्थवत् इति न्यायः न प्रवर्तते। अतः साधारणधर्मप्रयोगे पुरुषो व्याघ्र इव शूरः एतादृशस्थले समासवारणाय सामान्यप्रयोगे इति तत्र समासः प्रवर्तते। तदावश्यकमेव किल। तदावश्यकं सामान्यप्रयोगे इति समाहितम्। तदुत्तरं पुनः शङ्का क्रियते। उपमानस्य यथा साधारणधर्म अपेक्षा एवमेव उपमेयस्य साधारणधर्मवत्वेन इतरपरिच्छेदकत्वम् उपमानत्वं। साधारणधर्मवत्वेन इतरपरिच्छेद्यत्वम् उपमेयत्वम्। उपमेयस्यापि नित्यसापेक्षत्वं वर्तते किल। अतः अयं न्यायः अत्र प्रवर्तते न प्रवर्तते इति विचारः कथम्। अत्रापि असामर्थ्यं वर्तते। सविशेषणम् असमर्थवत् इति न्यायः प्रवर्तते। समासस्य प्रवृत्तिरेव नास्ति। सामान्यप्रयोगे इति किमर्थम् इति शङ्का अवशिष्टा किल। इति चेत् समाधानमुच्यते। उपमेयस्य नित्यसापेक्षत्वम् इति किल भवता उक्तं। तन्न उपमेयस्य उपमेयत्वं विधेयं न तत् नित्यसापेक्षम्। तथा च प्रकृते सापेक्षमसमर्थवत् इति उपमेयविषये तस्य न्यायस्य प्रवृत्तिः नास्ति। एवञ्च अत्र समासापत्तिः यद्यपि नास्ति तथापि प्रधानस्य सापेक्षत्वेन सापेक्षस्यापि प्रधानस्य समासः भवतीति पुरुषः व्याघ्र इव शूरः इत्यत्र समासवारणाय किम् आवश्यकम् सामान्यप्रयोगे इति। प्रधानस्य सापेक्षस्यापि समासः। किम् अत्र प्रमाणं सापेक्षस्यापि प्रधानस्य समासः इत्युक्तौ समर्थः पदविधिः। अयं विषयः तत्र स्पष्टः। कथं तत्र कष्टं श्रितः कष्टश्रितः द्वितीयाश्रितातीतपतितगताच्यस्तप्राप्तापन्नैः
तत्र समासः प्रवर्तते। महत् कष्टं श्रितः, महत् कष्टं, कष्ट शब्दस्य विशेषणं वर्तते। अत्र कष्टश्रितः इति समासः कुतो न भवति इति समर्थसूत्रे भाष्ये शङ्का कृता। तस्य समाधानमुक्तम् असामर्थ्यात् इति। कथम् असामर्थ्यं सापेक्षम् असमर्थं भवति इति। यदि सापेक्षम् असमर्थं भवति इत्युच्यते तर्हि राजपुरुषः अभिरूपः, राजपुरुषः दर्शनीयः, अत्रापि समासः न प्राप्नोति। राजपुरुषः अभिरूपः, दर्शनीयः, दर्शनीयः कः? पुरुषः, अत्रापि समासः न प्राप्नोति किल इति शङ्का। तस्य समाधानमुक्तं नैष दोषः प्रधानमत्र सापेक्षं भवति च प्रधानस्य सापेक्षस्य समासः इति समाधानमुक्तम्। प्रधानस्य सापेक्षस्य समासः। अतः यदि प्रधानं भवति तर्हि तस्य सापेक्षत्वेपि तत्र असामर्थ्यम् इति आक्षेपस्य अवकाशः नास्ति। तर्हि तथा च तत्र समासः भवत्येव। एवञ्च प्रकृते उपमेयस्य उपमेयत्वं नाम इतरपरिच्छेद्यत्वम्, उपमेयत्वं विधेयमेव, न तत् नित्यसापेक्षम्। एवं किल उक्तम्। उपमेयस्य उपमेयत्वं विधीयते, तस्य नित्यसापेक्षत्वं नास्ति। अत्र विचारः क्रियते। कथं विचारः? उपमेयस्य विधेयत्वं भवतु। विधेयत्वेन पूर्वं प्रतीतिः नास्ति। नाम उपमेयत्वविधानात् पूर्वं तस्य उपमेयत्वेन प्रतीतिः नास्ति। उपमेयत्वं विहितं, मुखादीनाम् उपमेयत्वेन प्रतीतिः वर्तते। तदनन्तरं प्रतीतस्य मुखादेः सिद्धत्वम् उपमेयत्वम्। इदानीं नित्यसापेक्षत्वं वर्तते, साधारणधर्मवद् इतरपरिच्छेद्यत्वं। दुर्वारं किल इति चेत् भवतु। उपमानस्यैव उपमेयस्यापि नित्यसापेक्षत्वम्। अत्र पक्षे नित्यसापेक्षस्य असामर्थ्याभावात् पुरुषो व्याघ्र इव शूरः समासः प्रसज्येत। तत्पक्षे तद्वारणाय सामान्या प्रयोगे इति पदम् आवश्यकम् इति मञ्जूषाकृता प्रतिपादितं वर्तते। इदानीं शङ्का जायते, उपमितं व्याघ्रादिभिः सामान्या प्रयोगे इति सूत्रे भाष्ये सामान्या प्रयोगे इत्यस्य ज्ञापकत्वम् उपपादितं, परन्तु अत्र तावत् चारितार्थ्यम् उपपादितं, वैयर्थ्यं नास्ति इत्युक्तं। परस्परं विरोधः किल इति आक्षेपः अवशिष्टः। मञ्जूषाकारस्य अयम् आशयः। सामान्याप्रयोगे इत्यस्य वैयर्थ्यं नास्ति। अतएव उद्योते किमुक्तं? वस्तुतस्तु ज्ञापनपरं भाष्यम् एकदेशिनः इति प्रतिपादितम्। अर्थात् ज्ञापकत्वं वैयर्थ्यं नास्ति। सामान्याप्रयोगे इत्यनेन किं लभ्यते इत्युक्तौ सा नित्यसापेक्षत्वेपि उपमेयस्य तत्र समासः भवत्येव। कथं लभ्यते इत्युक्तौ तत्र कैयटेन उल्लिखितं वर्तते। न्यायसिद्ध एव अर्धे लिङ्गदर्शनम् इदम्। इदं नाम सामान्याप्रयोगे।
न्यायसिद्धः न्यायतः सिद्धः तस्य प्रधानम् अर्थात् प्रधानस्य नित्यसापेक्षत्वेपि प्रधानस्य नाम विशेष्यवाचकस्य शब्दस्य नित्यसापेक्षत्वेपि तत्र सापेक्षमसमर्थवत् इति न्यायः तत्र न प्रवर्तते इति। प्रकृते उपमेयस्यापि नित्यसापेक्षत्वम् इति किल मतं तत्र कश्चन विशेषः वर्तते। नित्यसापेक्षत्वं समासप्रयोजकं न, किन्तु तस्य गमकत्वं नाम अभीष्टार्थावबोधकत्वं। प्रधानस्य नित्यसापेक्षत्वं नाम अभीष्टार्थावबोधकत्वं गमकं भवति। नित्यसापेक्षत्वं नाम गमकत्वं, गमकत्वं नाम अभीष्टार्थावबोधकत्वं। गमकत्वे विशेषणसम्बन्धः, अगमकत्वे विशेषणसम्बन्धः न भवति। अयं विषयः वृत्तिविचारे मञ्जूषायां नागेशेन स्पष्टीकृतः। किमुक्तं? गमकत्वे विशेषणसम्बन्धः, प्रधानस्य गमकत्वम् अर्थावबोधकत्वं बहुत्र दृश्यते। प्रधानस्य राजपुरुषः वृत्तिविचार ग्रन्थे अयं विषयः उपपादितः। राजपुरुषः दर्शनीयः, राजपुरुषः दर्शनीयः, राजपुरुषः उत्तमः, राजपुरुषः सुन्दरः। एवञ्च पुरुषः व्याघ्र इव शूरः इत्यादौ समासः प्राप्नोति। तद्वारणाय सामान्याप्रयोगे इति विशेषणम् आवश्यकम्। सामान्याप्रयोगे इत्येव नित्यसापेक्षप्रधानसमासे गमकं भवति। एवञ्च पुरुषः व्याघ्र इव पुरुषव्याघ्रः अत्र समासः सिद्ध्यति। पुरुषः व्याघ्र इव शूरः तत्र समास आपत्तिः नास्ति। नो चेत् पुरुषः व्याघ्र इव अत्रापि साधारणधर्मसम्बन्धः वर्तते। उपमाने इव उपमेयेपि आक्षिप्तसाधारणधर्मान्वयस्य तुल्यत्वेन तत्रापि कुत्र पुरुषः व्याघ्र इव तत्रापि समासः न भवेत्। अतः नित्यसापेक्षप्रधानसमासे गमकत्वबोधकं सामान्याप्रयोगे इति। इदानीम् अन्यः विषयः सादृश्यम् अतिरिक्तः अनतिरिक्तो वा इति। नैयायिकाः सादृश्यं न अतिरिक्तः पदार्थः इति अभिप्रयन्ति। सादृश्यं नाम किं? तद्भिन्नत्वे सति तद्गतभूयो धर्मवत्वम् इति। मुखे चन्द्रसादृश्यमेव एतादृशम् इति एवं रीत्या नैयायिकाः उपपादनं कुर्वन्ति। परन्तु नागेशभट्टः सादृश्यम् अतिरिक्तः पदार्थः इति उपपादयति। इवादियोगे चन्द्र इव मुखं साधारणधर्मसम्बन्धरूपा उपमा वाच्या। तत्र सादृश्यप्रतीतिः आर्थी पूर्वम् उपपादितं पूर्वस्मिन् पाठे मम्मट ग्रन्थ उपपादन संदर्भे। सदृशादियोगे सादृश्यप्रतीतिः शाब्दी उपमा। उपमा नाम साधारणधर्मसम्बन्धरूपा उपमा आर्थी। अयं भेदः। अत्र शङ्का जायते। न्यायदर्शने प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्त एवं रीत्या षोडश पदार्थाः षोडश षोडशत्वं कण्ठतः उक्तम्
द्रव्य गुण कर्म सामान्य विशेष समवायाभावाः साम द्रव्य गुण कर्म सामान्य विशेष समवाय अभाव सप्तपदार्थाः इति कणादः। इदानीं सादृश्यस्य अतिरिक्तपदार्थत्वे संख्याविरोधः आगच्छति किल इत्युक्तौ तस्य समाधानमुच्यते पदार्थसंख्या निबन्धने मुनेः तात्पर्यं नास्ति। तत्र गौतमस्य वचनं प्रमाणत्वेन प्रदर्श्यते। तैः किमुक्तं संख्यैकान्तसिद्धिः कारण अनुपपत्युपपत्तिभ्याम् इति। संख्यायाः एकान्तः नाम नियमः, संख्यायाः एकान्तस्य नियमस्य असिद्धिः कारणस्य नाम साधनस्य प्रमाणस्य अनुपपत्या असिद्ध्या उपपत्या सिद्ध्या च नाम प्रमाणस्य असिद्ध्या सिद्ध्या च नियमस्य उपपत्तिः इति। अभेदेपि सादृश्यं वर्तते इदानीं विव्रियते। अत्र प्रमाणं प्रदर्श्यते अकर्तरि च कारके संज्ञायाम् इति सूत्रस्थं भाष्यं प्रमाणम्। तत्र सूत्रे भाष्ये किमुक्तं भाष्यं परिशीलयामः। नैव युक्तमन्यसदृशाधिकरणे तथा ह्यर्थगतिः अब्राह्मणमानय इत्युक्ते ब्राह्मणसदृशं पुरुषमानयति नासौ लोष्टमानीय कृती भवति। अकर्तरीति कर्तृप्रतिषेधात् अन्यस्मिन् अकर्तरि कर्तृसदृशे कार्यं विज्ञास्यते किञ्चान्यत् अकर्तृ कर्तृसदृशं कारकं किञ्चान्यत् अकर्तृ कर्तृसदृशं कारकम् इत्युक्तं भाष्ये। एतद् विव्रियते। नैव युक्तम् इति न्यायः तत्र प्रस्तुतः। नैयुक्तम् इव युक्तं वा यत्र यस्मिन् वाक्ये तत्र ततः भिन्नं तत्सदृशं च प्रतीयते। तद्भिन्नं तत्सदृशम्। इदानीम् अकर्तरि च कारके संज्ञायाम् अकर्तरि पर्युदासः तस्य को वार्थः उक्तरीत्या कर्तृभिन्नं कर्तृसदृशं। कर्तृभिन्नं कर्तृसदृशं किं भवति कारकमेव भवति। अतः कारकग्रहणं मास्तु प्रत्याख्यातम्। अकर्तरीति कर्तृप्रतिषेधात् अन्यस्मिन् अकर्तरि कर्तृसदृशे कार्यं विज्ञायते इति भाष्यम्। एवञ्च कर्तृप्रतिषेधात् इत्यस्य आरोपित कर्तृबोधात् इत्यर्थः इति नागेशभट्टेन व्याख्यातम्। आरोपित कर्तृबोधात् आरोपित कर्तृत्वं नाम किं भवति कर्तृभिन्नं कारकान्तरं भवति। अभेदेपि सादृश्यम् इति अस्मात् भाष्यात् लभ्यते। सादृश्यं यदि भेदघटितमेव स्यात् तर्हि नैयुक्तम् इव युक्तम् इति परिभाषा वर्तते किल। नैव युक्तमन्यसदृशाधिकरणे अन्या सदृशा अन्या इति भेदघटितं भवति सदृशघटितमपि भवति। यदि सादृश्यं भेदघटितमेव स्यात् सदृशः तावन्मात्रमेव भवतु अन्यग्रहणं व्यर्थं स्यात्। तेन अभेदेपि सादृश्यम् इति लभ्यते। अभेदेपि यदि सादृश्यं स्यात् तर्हि शंका क्रियते सादृश्य प्रयोजकः साधारणधर्मः धर्मे साधारणत्वं भेदनियतं भवति उभयोः विद्यमानः धर्मः साधारणधर्मः इत्युच्यते। यदि अभेदेपि सादृश्यं तर्हि सादृश्य प्रयोजक साधारण धर्म संबंधः न भवति। अतः कथं तत्प्रयोज्यं सादृश्यं तत्र अंगीकर्तुं शक्यते कुत्र अभेदेपि सादृश्य स्थले इति
प्रश्नः तस्य समाधानमुच्यते मुखं मुखमिव अभेदः वर्तते आवृत्या भेदः एवञ्च आह्लादकत्वादि साधारण धर्मः वर्तते अनेक वृत्तित्वेन इदानीं साधारण धर्मत्वं नास्ति आह्लादकत्वादि धर्मः आवृत्या मुखस्य कल्पभेदेन कालभेदेन एवं आवृत्तिः कृता तत्र आह्लादकत्वं वर्तते आह्लादकत्वादेः अनेकवृत्तित्वेन तस्य साधारणधर्मत्वम् उपपद्यते आवृत्या अनेकत्वव्यवहारः कथम् एकस्य इति पुनः प्रश्नः तत्र भाष्यं प्रमाणत्वेन प्रदर्श्यते ऐवुन् सूत्रे भाष्ये एकां कपिलां सहस्रं ऋषयः एकैकशो दत्वा सर्वे ते सहस्रदक्षिणाः सम्पन्नाः इति किल भाष्यम् एकस्य आवृत्या अनेकत्वव्यवहारः तत्र कृतः स च व्यवहारः मुख्यः न तु गौणः अतः एकस्य आवृत्या अनेकत्वव्यवहारः घटते एकस्यैव आवृत्या अनेकत्वम् इत्युक्तं यदि अनेकत्वं स्वीक्रियते तर्हि रामरावणयोर्युद्धं रामरावणयोरिव अनन्वयालङ्कारः तत्रापि उपमैव अनन्वयस्य उच्छेदापत्तिः इति शङ्का अर्थात् एकस्य आवृत्या अनेकत्वं तद्वत् मुखं मुखमिव इत्यादावपि एकस्यैव मुखादेः कालभेदेन भेदात् उपमैव भवतु तर्हि अनन्वयोच्छेदापत्तिः इति शङ्का तस्य समाधानमुच्यते कालभेदेन कल्पितस्य भेदस्य शब्देन अप्रतिपाद्यत्वात् नात्र भेदनिबन्धना नात्र भेदनिबन्धना उपमा शब्देन प्रतिपाद्यत्वं नास्ति कालभेदेन भेदः कल्पितः स च शब्द अप्रतिपाद्यः अत्र उपमानानि सामान्यवचनैः इति सूत्रस्थं भाष्यं प्रमाणं कानि पुनः उपमानानि किमुक्तं यदि यदेव उपमानं तदेव उपमेयं कैः उपमार्थः किमुक्तं भाष्ये गौरिव गौः इति प्रश्नः यदेव उपमानं तदेव अनेन भाष्येन तयोः अभेदः सूचितः अभेदपक्षे दोषप्रदर्शनपरम् इदं भाष्यं गौरिव गौः इत्यत्र उभयोः एकत्वात् इव शब्दप्रयोगस्य किं प्रयोजनं कैः उपमार्थः इव शब्दः किमर्थं प्रयुक्तः इति प्रश्नः कृतः यतरपरिच्छेद्यत्व यतरपरिच्छेदकत्वरूपस्य उपमानोपमेयभावस्य एकत्र असम्भवात् इव शब्दप्रयोगस्य अभेदस्थले कुतः आवश्यकता इति आक्षेपः कृतः अभेदेपि सादृश्याङ्गीकारेण तद्वाचक सदृशादीनां प्रयोगस्य औचित्यात् अवाचक इवादि प्रयोगः असङ्गतः ततश्च यदेव उपमानं तदेव उपमेयम् इत्युक्तौ उपमानानि सामान्यवचनैः उपमानम् उपमेयैः समस्यते इति तत्र भेदः उपपाद्यते एवञ्च यदि अभेदः तर्हि अस्य सूत्रस्य वैयर्थ्यम् उपमालङ्कारस्य उक्तिसम्भव एव नास्ति इति प्रश्नकर्तुः आशयः एवम् आक्षेपः कृतः तस्य समाधानम् अग्रिमपाठे भविष्यति।